श्री गोवर्धनाष्टक। श्री गोवर्धनाय नमः। नीलस्तंभोज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरमगोवर्धनो नः। पीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शरमगोवर्धनो नः। आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरमगोवर्धनो नः। अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरमगोवर्धनो नः। श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरमगोवर्धनो नः। कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनैर्मानसामर्त्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शरमगोवर्धनो नः। यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शरमगोवर्धनो नः। गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरिपरिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शरमगोवर्धनो नः। यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिह करोत् त्यद्रिराजे सवासम्। नीलस्तंभोज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरमगोवर्धनो नः। पीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शरमगोवर्धनो नः। आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरमगोवर्धनो नः। अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः
कृष्णोपज्ञं जगति सुरभि सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरमगोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्कर परवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरमगोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनेर्मानसामर्थ्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शरमगोवर्धनो नः यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यदव्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शरमगोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरिपरिलुठ देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शरमगोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरमगोवर्धनो नः भीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शरमगोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नं धन्यः सोऽयं प्रथयतु सदा शरमगोवर्धनो नः अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभि सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरमगोवर्धनो नः श्रीगान्धर्वादयित सरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्कर परवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरमगोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनेर्मानसामर्थ्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शरमगोवर्धनो नः यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यदव्रजमृगदृशा मर्पणाद्विग्रहस्य
घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकेः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसेः कुञ्जैस्तल्पोपरि परिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शर्म गोवर्धनो नः भीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शर्म गोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावाह्वलिरमलिनैर्मानसामर्त्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शर्म गोवर्धनो नः यस्याध्यक्षः सकलहठिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकेः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसेः कुञ्जैस्तल्पोपरि परिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा
शरम गोवर्धनो नः पीतो यस्माद् परिगणयन् बान्धव स्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शरम गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरम गोवर्धनो नः अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरम गोवर्धनो नः श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरम गोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनैर्मानसामर्थ्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शरम गोवर्धनो नः यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यदव्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शरम गोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरिपरिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शरम गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिह करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरम गोवर्धनो नः पीतो यस्माद् परिगणयन् बान्धव स्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं स प्रौढात्मा प्रथयतु सदा शरम गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरम गोवर्धनो नः अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरम गोवर्धनो नः श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्
रस्वनं संचरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शर्मगोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनेर्मानसामर्त्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शर्मगोवर्धनो नः यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शर्मगोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरि परिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शर्मगोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्दया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शर्मगोवर्धनो नः पीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शर्मगोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शर्मगोवर्धनो नः अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्मगोवर्धनो नः श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं संचरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शर्मगोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनेर्मानसामर्त्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शर्मगोवर्धनो नः यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शर्मगोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरि परिलुठत् देवयन्ती परीतेः
पुण्याङ्गस्त्रीः प्रथयतु सदा शर्म गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिह करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरम गोवर्धनो नः पीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शरम गोवर्धनो नः आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरम गोवर्धनो नः अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरम गोवर्धनो नः श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरम गोवर्धनो नः कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनैर्मानसामर्त्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शरम गोवर्धनो नः यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चः श्यामप्रस्थः प्रथयतु सदा शरम गोवर्धनो नः गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरिपरिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शरम गोवर्धनो नः यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिह करोत् त्यद्रिराजे सवासम् नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरम गोवर्धनो नः पीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शरम गोवर्धनो नः
आविष्कृत्य प्रकटमुकुटाटोपमङ्गं स्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरमगोवर्धनो नः। अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः। शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरमगोवर्धनो नः। श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरमगोवर्धनो नः। कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः धौतग्रावावलिरमलिनेर्मानसामर्थ्यसिन्धोर्वीचिव्रातः प्रथयतु सदा शरमगोवर्धनो नः। यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यदव्रजमृगदृशा मर्पणाद्विग्रहस्य घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शरमगोवर्धनो नः। गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरिपरिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शरमगोवर्धनो नः। यस्तुष्टात्मा स्फुटमनुपठे छद्धया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत् त्यद्रिराजे सवासम्। नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शरमगोवर्धनो नः। भीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शरमगोवर्धनो नः। आविष्कृत्य प्रकटमुकुटाटोपमङ्गं स्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नां धन्यः सोऽयं प्रथयतु सदा शरमगोवर्धनो नः। अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभिः सैरिभिः क्रीडयाढ्यः। शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शरमगोवर्धनो नः। श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शरमगोवर्धनो नः। कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः
धौतग्रावावलिरमलिनेर्मानसामर्त्य सिन्धोर्वीचिव्रातः प्रथयतु सदा शर्म गोवर्धनो नः। यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य। घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः। गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरि परिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शर्म गोवर्धनो नः। यस्तुष्टात्मा स्फुटमनुपठे छद्दया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य। सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत् त्यद्रिराजे सवासम्। नीलस्तम्भोज्ज्वलरुचिभरैर्मण्डिते बाहुदण्डे छत्रच्छायां दददघरिपोर्लब्धसप्ताहवासः। धारापातग्लपितमनसां रक्षिता गोकुलानां कृष्णप्रियान् प्रथयतु सदा शर्म गोवर्धनो नः। भीतो यस्माद् परिगणयन् बान्धवस्नेहबन्धान् सिन्धावद्रिस्त्वरितमविशत् पार्वती पूर्वजोऽपि। यस्तं जम्बुदविषमकुरुतां स्तम्भसम्भेदशून्यं सप्रौढात्मा प्रथयतु सदा शर्म गोवर्धनो नः। आविष्कृत्य प्रकटमुकुटाटोपमङ्गमस्थवीयः शैलोऽस्मीति स्फुटमविदधत् तुष्टिविस्फारदृष्टिः। यस्मै कृष्णः स्वयमरसयद् वल्लभैर्दत्तमन्नं धन्यः सोऽयं प्रथयतु सदा शर्म गोवर्धनो नः। अद्याप्यूर्जप्रतिपदि महान् भ्राजते यस्य यज्ञः कृष्णोपज्ञं जगति सुरभि सैरिभिः क्रीडयाढ्यः। शस्पालम्बोत्तमतटया यः कुटुम्बं पशूनां सोऽयं भूयः प्रथयतु सदा शर्म गोवर्धनो नः। श्रीगान्धर्वादयितसरसि पद्मसौरभ्यरत्नं हृत्वा शङ्कोत्करपरवशैर्रस्वनं सञ्चरद्भिः। अम्भः शोधप्रहरिककुले नाकुले नानुयाते वातैर्जुष्टः प्रथयतु सदा शर्म गोवर्धनो नः। कंसारातेस्तरिविलसिते रातरानङ्गरङ्गे रावीरीणां प्रणयमभितः पात्रमुन्मीलयन्त्यः। धौतग्रावावलिरमलिनेर्मानसामर्त्य सिन्धोर्वीचिव्रातः प्रथयतु सदा शर्म गोवर्धनो नः। यस्याध्यक्षः सकलहटिना माददे चक्रवर्ती शुक्लं नान्यद्व्रजमृगदृशा मर्पणाद्विग्रहस्य। घट्यस्योच्चैर्मधुकररुच स्तस्य दाम प्रपञ्चेः श्यामप्रस्थः प्रथयतु सदा शर्म गोवर्धनो नः। गान्धर्वायः सुरतलकहो द्यामतावावदूकः क्लान्तस्रोत्रोत्पलवलयभिः क्षिप्तपिञ्छावतंसः कुञ्जैस्तल्पोपरि परिलुठत् देवयन्ती परीतेः पुण्याङ्गस्त्रीः प्रथयतु सदा शर्म गोवर्धनो नः। यस्तुष्टात्मा स्फुटमनुपठे छद्दया शुद्धयान्तर्मध्यः पद्याष्टमचटुलः सुष्ठु गोवर्धनस्य। सान्द्रं गोवर्धनधरपद द्वन्द्वशोणारविन्दे विन्दन प्रेमोत्करमिः करोत्
त्यद्रिराजे सवासम।